தசகம் 3 பக்தி பிரார்த்தனா சாந்திரானந்தராகம். படந்தோ நாமானி பிரமதபரசிந்தோ நிபதிதாக ஸ்மரந்தோ ரூபம் தே வரதகதயந்தோ குணகதாக चरन्तो ये भक्ताः त्वयि खलु रमन्ते परममून् अहं धन्यान् मन्ये समधिगत सर्वाभिलषितान् पठन्तो नामानि प्रमदवरसिन्धौ निपतिताः चरन्तो रूपं ते वरदगतयन्तो गुणकथाः चरन्तो ये भक्ताः त्वयि खलु रमन्ते परममून् अहं धन्यान् मन्ये समधिगत सर्वाभिलषितान्. गतक्लिष्टं कष्टं तव चरणसेवारसभरेऽपि अनासक्तं चित्तं भवति भद विष्णो गुरुदयां भवत्पादाम्भोज स्मरणरसिको नाम निवहान् अहं गायं गायं गुहचन विवत्स्यामि विजने. गतक्लिष्टं कष्टं तव चरणसेवारसभरेऽपि अनासक्तं चित्तं भवति भद विष्णो गुरुदयां भवत्पादाम्भोज स्मरणरसिको नाम निवहान् अहं गायं गायं गुहचन विवत्स्यामि विजने. कृपा ते जाता चेत् किमिव नहि लभ्यं तनुभृतां मदीयक्लेशौघ प्रशमनदशा नाम गीयति न के लोकेऽस्मिन् न निशमयि शोघाभिरहिताः भवद्भक्ता मुक्ताः सुखगतिमसक्ता विदधते. कृपा ते जाता चेत् किमिव नहि लभ्यं धनुभृतां मदीयक्लेशौघ प्रशमनदशा नाम गीयति न के लोकेऽस्मिन् न निशमयि शोघाभिरहिताः भवद्भक्ता मुक्ताः सुखगतिमसक्ता विदधते. मुनिप्रौढारूढा जगति खलु गूढात्मगतयो भवत्पादाम्भोज स्मरणविरुजो नारदमुखाः छरन्धीशस्वैरं सततपरिनिर्बाधपरचित् सदानन्दाद्वैत प्रसरपरिमग्ना किमपरं. मुनिप्रौढारूढा जगति खलु गूढात्मगतयो भवत्पादाम्भोज स्मरणविरुजो नारदमुखाः छरन्धीसस्वैरं सततपरिनिर्बाधपरचित् सदानन्दाद्वैत प्रसरपरिमग्ना किमपरं. भवद्भक्तिस्फीता भवतु मम सैव प्रशमयेत् अशेषक्लेशौघं न खलु हृदि सन्देहकणिका न चेद्व्यासस्योक्तिः तव च वचनं नैगमवचो। भवेन्मिथ्यारथ्या पुरुषवचनप्रायमखिलं भवद्भक्तिस्फीता भवतु मम सैव प्रशमयेत् अशेषक्लेशौघं न खलु हृदि सन्देहकणिका न चेत् व्यासस्योक्तिः तव च वचनं नैगमवचो भवेन्मिथ्यारथ्या पुरुषवचनप्रायमखिलं भवद्भक्तिस्तावत् प्रमुखमधुराद्वद्गुणरसात् किमप्यारूढा चेत्तखिलपरितापप्रशमनी पुनः शान्ते स्वान्ते विमलपरिबोधोदयमिलन् महानन्दाद्वैतं दिशति किमितः प्रार्थ्यमपरं भवद्भक्तिस्तावत् प्रमुखमधुराद्वद्गुणरसात् किमप्यारूढा चेत्तखिलपरितापप्रशमनी पुनः शान्ते स्वान्ते विमलपरिबोधोदयमिलन् महानन्दाद्वैतं दिशति किमितः प्रार्थ्यमपरं विधूय क्लेशान्मे गुरुचरणयुग्मं धृतरसं भवच्छेत्रप्राप्तौ करमपि च ते भोजनविधौ भवन्मूर्त्यालोके नयनमदते पादतुलसी परिघ्राणे घ्राणं श्रवणमपि ते चारुचरिते विधूय क्लेशान्मे गुरुचरणयुग्मं धृतरसं भवच्छेत्रप्राप्तौ करमपि च ते पूरणविधौ भवन्मूर्त्यालोके नयनमदते पादतुलसी परिघ्राणे घ्राणं श्रवणमपि ते चारुचरिते प्रबोधाधिव्याधि प्रसभचलिते मामघहृदि त्वदीयं त्वद्रूपं परमरसचिद्रूपमुदीयात् उदञ्चत् रोमाञ्चो गलितबहुहर्ष शृणिवको यदा विस्मर्यासं दुर्भशमपीडा परिभवान् प्रबोधाधिव्याधि प्रसभचलिते मामघहृदि त्वदीयं त्वद्रूपं परमरसचिद्रूपमुदीयात् उदञ्चत् रोमाञ्चो गलितबहुहर्षाश्रुणिवको यदा विस्मर्यासं दुर्भसमपीडा परिभवान् मरुद्गेहाधीश त्वयि खलु पराञ्चोऽभिसुखिनः भवस्नेही सोऽहं सुबहु परितप्ये च किमिदम् अकीर्तिस्ते मा भूत् वरदगतपारं प्रशमयन् भवद्भक्तोस्तं जडिति कुरु मां कंसधमन मरुद्गेहाधीश त्वयि खलु पराञ्चोऽभिसुखिनः भवस्नेही सोऽहं सुबहु परितप्ये च किमिदम् अकीर्तिस्ते मा भूत् वरदगतपारं प्रशमयन् भवद्भक्तोस्तं। प्राप्तोस्तं सं झटिति कुरु मां कंसदमन। किमुक्तैर्भूयोभिः तव हि करुणा यावदुदीयात् अहं तावदेव प्रहितविविधार्थप्रलपितः। पुरक्लृप्ते पादे वरदधवनिष्यामि दिवशान् यथा शक्तिव्यक्तं नतिनुधिनिषेवा विरचयन्। किमुक्तैर्भूयोभिः तव हि करुणा यावदुदीयात् अहं तावदेव प्रहितविविधार्थप्रलपितः। पुरक्लृप्ते पादे वरदधवनिष्यामि दिवशान् यथा शक्तिव्यक्तं नदिनुदिनिषेवा विरचयन्। श्रीहरये नमः। पठन्तो नामानि प्रमथभरसिन्धौ निपतिताः स्मरन्तो रूपं ते वरदगतयन्तो गुणकथाः चरन्तो ये भक्ताः त्वयि खलु रमन्ते परममून् अहं धन्यान् मन्ये समधिगत सर्वाभिलषितान्। कदक्लिष्टं कष्टं तव चरणसेवा रसभरेऽपि अनासक्तं चित्तं भवति पदविष्णो गुरुदयां। भवत्पादाम्भोज स्मरणरसिको नाम निवहान् अहं गायं गायं गुहजन विवश्यामि विजने। कृपा ते जादा चेत् किमिव न हि लभ्यं धनुप्रतां मदीयक्लेशौघ प्रशमनदशा नाम कियति। न के के लोकेऽस्मिन् अनिशमयि सोगाभिरहिताः भवद्भक्ता मुक्ताः सुखगतिमसक्ता विदधते। मुनिप्रौढारूढा जगति खलु गूढात्मगतयो भवत्पादाम्भोज स्मरणविरुजो नारदमुखाः चरन्दीशस्वैरं सततपरिनिर्बाधपरचित् सदानन्दाद्वैत प्रसरपरिमग्ना किमपरं भवद्भक्तिस्फीता भवतु मम सैव प्रशमयेत् अशेषक्लेशौघं न खलु हृदि सन्देहकणिका। न चेद्याशस्योक्तिः तव च वचनं नैकमवचो भवेन्मिथ्यारक्त्या पुरुषवचनप्रायमखिलं। भवद्भक्तिस्तावत् प्रमुखमधुरा त्वद्गुणरसात् किमप्यारूढा चेत् अखिलपरितापप्रशमनी। पुनः शान्ते स्वान्ते विमलपरिबोधो दयमिलन् महानन्दाद्वैतं दिशति किमित प्रार्थ्यमपरं। विधूय क्लेशान्मे गुरुचरणयुग्मं धृतरसं भवक्षेत्रप्राप्तौ करमभिचते भोजनविधौ। भवन्मूर्त्या लोके नयनमदते पादतुलसी परिघ्राणिघ्राणं श्रवणमपि ते चारुचरिते। प्रबुधादिव्याधि प्रसभचलिते मामकहृदि त्वदीयं त्वद्रूपं परमरसचिद्रूपमुदीयात्। उदञ्चत् रोमाञ्चो गलितबहुहर्ष शृणिवहो यदा विस्मर्यासं दुर्भसमपीडा परिभवान्। मरुद्गेहाधीश त्वयि खलु पराञ्चोऽभिषुखिनः भवस्नेही सोऽहं सुबहु परितप्ये च किमिदम् अकीर्तिस्ते मा भूत् वरदगतपारं प्रशमयन् भवद्भक्तोस्तं झटिति कुरु मां कंसदमन किमुक्तैर्भूयोभिः तव हि करुणा यावद् दियात् अहं तावद्देव प्रहितविविधार्थप्रलपितः पुरक्लृप्ते बाधे वरद तव नेष्यामि दिवशान् यथा शक्तिव्यक्तं नदिनुदि निषेवा विरचयन्। श्रीहरये नमः।